मदीन् द्वा साधयामि ज्योतिष्कृतं द्वा साधयामि ज्योतिर्विदं द्वा साधयामि भास्वतीन् द्वा साधयामि ज्वलन्तीन् द्वा साधयामि मल्मला भवन्तीन् द्वा साधयामि दीप्यमानान् द्वा साधयामि रोचमानान् द्वा साधयामि यजस्रान् द्वा साधयामि बृहज्योतिषन् द्वा साधयामि बोधयन्तीन् द्वा साधयामि दीपं दर्शयामि। ॐ ब्रह्मणः पूर्णं दधाति मधव्योसानीति एकधा ब्रह्मण उपहरति एकधैव यजमान दधाति। शुद्धाचमनीयं समर्पयामि। परमं परगुं सदा पश्यन्त सूरजः दिवेव चक्षुरा तदं तद्विप्र स्वविपन्यभो जागृवां दस्समिन्धते विष्णोर्यत्वारमं परम् आप्त्या अनन्तराजाय सर्वस्तोमोदिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै वतेनः आप्नोति सर्वं जगति। विद्महे वासुदेवाय धीमहि प्रचोदयात्। प्रियमेधासो अर्चदा अर्चन्त उत पुरन्न धृट्वर्चदार्चद प्रार्चदा जन्मान्तरकृतानि जातानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सलान्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन। नमस्कारान् समर्पयामि। रजाध्यानावाहनादि षोडशोपचारपूजया आवाहित मण्डपस्थितदेवताभ्यो नमः। सुप्रीता सुप्रसन्नाः वरदा भवन्तु। కొబ్బరికాయ. बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः।